चरकसंहिता विमानस्थानम् अष्टमोऽध्यायः रोगभिषग्जितीयविमानम्। अथातो रोगभिषग्जितीयं विमानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। बुद्धिमान् आत्मनः कार्यगुरुलाघवं कर्मफलमनुबन्धन् देशकालौ च विदित्वा युक्तिदर्शनाद् भिषग्बुभूषुः शास्त्रमेवादितः परीक्षेत। विविधानि हि शास्त्राणि भिषजां प्रचरन्ति लोके, तत्र यन्मन्येत सुमहद्यशस्वी धीरपुरुषासेवितमर्थबहुलमाप्तजनपूजितं त्रिविधशिष्यबुद्धिहितमपगतपुनरुक्तदोषमार्षं सुप्रणीतसूत्रभाष्यसंग्रहक्रमं स्वाधारमनवपतितशब्दमकष्टशब्दं पुष्कलाभिधानं क्रमागतार्थमर्थतत्त्वविनिश्चयप्रधानं संगतार्थमसङ्कुलप्रकरणमाशुप्रबोधकं लक्षणवच्चोदाहरणवच्च तदभिप्रपद्येत शास्त्रम्। शास्त्रं हि एवंविधममल इवादित्यस्तमो विधूय प्रकाशयति सर्वम्। ततोऽनन्तरमाचार्यं परीक्षेत तद्यथा पर्यवदातश्रुतं परिदृष्टकर्माणं दक्षिणं शुचिं जितहस्तमुपकरणवन्तं सर्वेन्द्रियोपपन्नं प्रकृतिज्ञं प्रतिपत्तिज्ञमनुपस्कृतविद्यमनहङ्कृतमनसूयकमकोपनं क्लेशक्षमं शिष्यवत्सलमध्यापकं ज्ञापनसमर्थं चेति। एवं गुणो हि आचार्यः सुक्षेत्रमार्तवो मेघ इव शस्यगुणैः सुशिष्यमाशु वैद्यगुणैः सम्पादयति। तमुपसृत्यारिराधयिषुरुपचरेदग्निवच्च देववच्च राजवच्च पितृवच्च भर्तृवच्चाप्रमत्तः। ततस्तत्प्रसादात् कृत्स्नं शास्त्रमधिगम्य शास्त्रस्य दृढतायामभिधानस्य सौष्ठवेऽर्थस्य विज्ञाने वचनशक्तौ च भूयो भूयः प्रयतेत सम्यक्। तत्र उपायाननुव्याख्यास्यामः। अध्ययनम् अध्यापनं तद्विद्यसम्भाषा चेत्युपायाः। तत्रायमध्ययनविधिः कल्यः कृतक्षणः प्रातरुत्थायोपव्यूषं वा कृत्वावश्यकमुपस्पृश्योदकं देवर्षिगोब्राह्मणगुरुवृद्धसिद्धाचार्येभ्यो नमस्कृत्य समे शुचौ देशे सुखोपविष्टो मनःपुरःसराभिर्वाग्भिः सूत्रमनुक्रामन् पुनः पुनरावर्तयेद् बुद्ध्वा सम्यगनुप्रविश्यार्थतत्त्वं स्वदोषपरिहारार्थं परदोषप्रमाणार्थं च एवं मध्यन्दिनेऽपराह्णे रात्रौ च शश्वदपरिहापयन्नध्ययनमभ्यस्येत् इति अध्ययनविधिः। अथ अध्यापनविधिः। अध्यापने कृतबुद्धिराचार्यः शिष्यमेवादितः परीक्षेत तद्यथा प्रशान्तमार्यप्रकृतिकम् अक्षुद्रकर्माणं ऋजुचक्षुर्मुखनासावंशं तनुरक्तविशदजिह्वमविकृतदन्तौष्ठममिन्मिनं धृतिमन्तमनहङ्कृतं मेधाविनं वितर्कस्मृतिसम्पन्नमुदारसत्त्वं तद्विद्यकुलजमथवा तद्विद्यवृत्तं तत्त्वाभिनिवेशिनमव्यङ्गमव्यापन्नेन्द्रियं निभृतमनुद्धतमर्थतत्त्वभावकमकोपनमव्यसनिनं शीलशौचाचारानुराग दाक्ष्यप्रादक्षिण्योपपन्नमध्ययनाभिकाममर्थविज्ञाने कर्मदर्शने चानन्यकार्यमलुब्धमनलसं सर्वभूतहितैषिणमाचार्य सर्वानुशिष्टिप्रतिकरमनुरक्तं च एवं गुणसमुदितमध्याप्यमाहुः। एवंविधम् अध्ययनार्थिनम् उपस्थितम् आरिराधयिषुम् आचार्योऽनुभाषेत। उदगयने शुक्लपक्षे प्रशस्ते हनि तिष्यहस्तश्रवणाश्वयुजामन्यतमेन नक्षत्रेण योगमुपगते भगवति शशिनि कल्याणे च करणे मैत्रे मुहूर्ते मुण्डः कृतोपवासः स्नातः काषायवस्त्रसंवीतः
सगन्धहस्तः समिधोऽग्निमाज्यमुपलेपनमुदकुम्भान् माल्यदामदीपहिरण्यहेमरजतमणिमुक्ता विद्रुमक्षौमपरिधीन् कुशलाजसर्षपाक्षतांश्च शुक्लानि सुमनांसि ग्रथितानि मेध्यान् भक्षान् गन्धांश्च घृष्टानादायोपतिष्ठस्वेति। स तथा कुर्यात्। तमुपस्थितमाज्ञाय समे शुचौ देशे प्राक्प्रवणे उदक्प्रवणे वा चतुष्किष्कुमात्रैः चतुरस्रं स्थण्डिलं गोमयोदकेनोपलिप्तं कुशास्तीर्णं सुपरिहितं परिधिभिश्चतुर्दिशं यथोक्तचन्दनोदकुम्भक्षौम हेमहिरण्यरजत मणिमुक्ता विद्रुमालङ्कृतं मेध्यभक्षगन्ध शुक्लपुष्पलाजसर्षपाक्षतोपशोभितं कृत्वा तत्र पालाशीभिरैङ्गुदीभिरौदुम्बरीभिर्माधुकीभिर्वा समिद्भिरग्निमुपसमाधाय प्राङ्मुखः शुचिरध्ययनविधिमनुविधाय मधुसर्पिर्भ्यां त्रिस्त्रिर्जुहुयादग्निमाशीः सम्प्रयुक्तैर्मन्त्रैर्ब्रह्माणमग्निं धन्वन्तरिं प्रजापतिमश्विनाविन्द्रं ऋषीश्च सूत्रकारानभिमन्त्रयमाणः पूर्वं स्वाहेति। शिष्यश्चैनमन्वा लभेत हुत्वा च प्रदक्षिणमग्निमनुपरिक्रामेत्। परिक्रम्य ब्राह्मणान् स्वस्ति वाचयेत् भिषजश्चाभिपूजयेत्। अथैनमग्निसकाशे ब्राह्मणसकाशे भिषक्सकाशे चानुशिष्यात् ब्रह्मचारिणा श्मश्रुधारिणा सत्यवादिना मांसादेन मेध्यसेविना निर्मत्सरेणा शस्त्रधारिणा च भवितव्यं। न च ते मद्वचनात् किञ्चिदकार्यं स्यादन्यत्र राजद्दुष्टात् प्राणहराद् विपुलादधर्म्यादनर्थसम्प्रयुक्ताद् वाप्यर्थात् मदर्पणेन मत्प्रधानेन मदधीनेन मत्प्रियहितानुवर्तिना च शश्वद्भवितव्यं। पुत्रवद्दासवदर्थिवच्चोपचरतानुवस्तव्योऽहम्। अनुत्सुकेनावहितेनानन्यमनसा विनीतेनावेक्ष्यावेक्षकारिणानसूयकेन चाभ्यनुज्ञातेन प्रविचरितव्यम्। अनुज्ञातेन चाननुज्ञातेन च प्रविचरता पूर्वं गुरुवर्थोपाहरणे यथाशक्ति प्रयतितव्यम्। कर्मसिद्धिमर्थसिद्धं यशोलाभं प्रेत्य च स्वर्गमिच्छता भिषजा त्वया गोब्राह्मणमादौ कृत्वा सर्वप्राणभृतां शर्माशासितव्यमहरहरुत्तिष्ठता चोपविशता च सर्वात्मना चातुराणामारोग्याय प्रयतितव्यम्। जीवितहेतोरपि चातुरेभ्यो नाभिद्रोग्धव्यम्। मनसापि च परस्त्रियो नाभिगमनीयास्तथा सर्वमेव परस्वं निभृतवेषपरिच्छदेन भवितव्यम्। अशौण्डेनापापेनापापसहायेन च श्लक्ष्णशुक्लधर्म्यशर्म्य धन्यसत्यहितमितवचसा देशकालविचारिणा स्मृतिमता ज्ञानोत्थानोपकरणसम्पत्सु नित्यं यत्नवता च न च कदाचिद्राजद्विष्टानां राजद्वेषिणां वा महाजनद्विष्टानां महाजनद्वेषिणां वाप्यौषधमनुविधातव्यं। तथा सर्वेषामत्यर्थविकृतदुष्टदुःखशीलाचारोपचाराणामनपवादप्रतिकारणां मुमुर्षूणां च तथैवासन्निहितेश्वराणां स्त्रीणामनध्यक्षाणां वा न च कदाचित् स्त्रीदत्तमामिषमादातव्यमननुज्ञातं भर्त्राथवाध्यक्षेण आतुरकुलै चानुप्रविशता विदितेनानुमतप्रवेशिना सार्धं पुरुषेण सुसंवीतेनावाक्शिरसा स्मृतिमता स्तिमितेनावेक्ष्यावेक्ष्य मनसा सर्वमाचरता सम्यगनुप्रवेष्टव्यम्।
अनुप्रविश्य च वाङ्मनोबुद्धीन्द्रियाणि न क्वचित् प्रणिधातव्यान्यन्यत्रातुरादातुरोपकारार्थादातुरगतेष्वन्येषु वा भावेषु न चातुरकुलप्रवृत्तयो बहिर्निश्चारयितव्याः। रसितं चायुषः प्रमाणमातुरस्य जानतापि त्वया न वर्णयितव्यं तत्र यत्रोच्यमानमातुरस्यान्यस्य वाप्युपघाताय सम्पद्यते। ज्ञानवतापि च नात्यर्थमात्मनो ज्ञाने विकथितव्यम्। आप्तादपि हि विकथमानादत्यर्थमुद्विजन्त्यनेके। न चैव हि अस्ति सुतरमायुर्वेदस्य पारं तस्मादप्रमत्तः शश्वदभियोगमस्मिन् गच्छेत्। एतच्च कार्यम् एवं भूयश्च वृत्तसौष्ठवमनसूयता परेभ्योऽप्यागमयितव्यम्। कृत्स्नो हि लोको बुद्धिमतामाचार्यः शत्रुश्चाबुद्धिमताम्। अतश्चाभिसमीक्ष्य बुद्धिमतामित्रस्यापि धन्यं यशस्यमायुष्यं पौष्टिकं लौक्यमभ्युपदिशतो वचः श्रोतव्यमनुविधातव्यै चेति। अतः परमिदं ब्रूयात् देवताग्निद्विजगुरुवृद्धसिद्धाचार्येषु ते नित्यं सम्यग्वर्तितव्यम्। तेषु ते सम्यग्वर्तमानस्यायमग्निः सर्वगन्धसरत्नबीजानि यथेरिताश्च देवताः शिवाय स्युः। अतोऽन्यथा वर्तमानस्याशिवायेति। एवं ब्रुवति चाचार्ये शिष्यः तथा इति ब्रूयात्। यथोपदेशं च कुर्वन्नध्याप्यः अतोऽन्यथा तु अनध्याप्यः। अध्याप्यमध्यापयन् हि आचार्यो यथोक्तैश्चाध्यापनफलैर्योगमाप्नोत्यन्यैश्चानुक्तैः श्रेयस्करैर्गुणैः शिष्यमात्मानै च युनक्ति इति अध्यापनविधिरुक्तः। सम्भाषाविधिमत ऊर्ध्वं व्याख्यास्यामः। भिषक् भिषजा सह सम्भाषेत। तद्विद्यसम्भाषा हि ज्ञानाभियोगसंहर्षकरी भवति। वैशारद्यमपि चाभिनिर्वर्तयति। वचनशक्तिमपि चाधत्ते। यशश्चाभिदीपयति। पूर्वश्रुते च सन्देहवतः पुनः श्रवणात् श्रुतसंशयमपकर्षति। श्रुते चासन्देहवतो भूयोऽध्यवसायमभिनिर्वर्तयति। अश्रुतमपि च कञ्चिदर्थं श्रोत्रविषयमापादयति। यच्चाचार्यः शिष्याय शुश्रूषवे प्रसन्नः क्रमेणोपदिशति। गुह्याभिमतमर्थजातं तत् परस्परेण सह जल्पन् पिण्डेन विजिगीषुराह संहर्षात्। तस्मात् तद्विद्यसम्भाषामभिप्रशंसन्ति कुशलाः। द्विविधा तु खलु तद्विद्यसम्भाषा भवति। सन्धायसम्भाषा विगृह्यसम्भाषा च। तत्र ज्ञानविज्ञानवचनप्रतिवचनशक्तिसम्पन्नेनाकोपनेन अनुपस्कृतविद्येन अनसूयकेन अनुनेयेन अनुनयकोविदेन क्लेशक्षमेण प्रियसम्भाषणेन च सह सन्धायसम्भाषा विधीयते। तथाविधेन सह कथयन् विस्रब्धः कथयेत्। पृच्छेदपि च विस्रब्धः। पृच्छते चास्मै विस्रब्धाय विशदमर्थं ब्रूयात्। न च निग्रहभयादुद्विजेत। निगृह्य चैनन्न हृष्येत्। न च परेषु विकथ्येत। न च मोहादेकान्तग्राही स्यात्। न चाविदितमर्थमनुवर्णयेत्। सम्यक् चानुनयेनानुनयेत्। तत्र चावहितः स्यात् इति अनुलोमसम्भाषाविधिः। अत ऊर्ध्वमितरेण सह विगृह्य सम्भाषायां जल्पेच्छ्रेयसा योगमात्मनः पश्यन्। प्रागेव च जल्पाज्जल्पान्तरं परावरान्तरं परिषद्विशेषांश्च सम्यक् परीक्षेत। सम्यक् परीक्षा हि
बुद्धिमतां कार्यप्रवृत्तिनिवृत्तिकालौ शंसति। तस्मात् परीक्षामभिप्रशंसन्ति कुशलाः। परीक्षमाणस्तु खलु परावरान्तरमिमान् जल्पकगुणान् श्रेयस्करान् दोषवतश्च परीक्षेत सम्यक्। तद्यथा श्रुतं विज्ञानं धारणं प्रतिभानं वचनशक्तिरिति। एतान् गुणान् श्रेयस्करान् आहुः इमान् पुनर्दोषवतः। तद्यथा कोपनत्वमवैशारद्यं भीरुत्वमधारणत्वमनवहितत्वमिति। एतान् गुणान् गुरुलाघवतः परस्य चैवात्मनश्च तुलयेत्। तत्र त्रिविधः परः सम्पद्यते। प्रवरः प्रत्यवरः समो वा गुणविनिक्षेपतः न त्वेव कार्त्स्न्येन। परिषत्तु खलु द्विविधा ज्ञानवती मूढपरिषच्च। सैव द्विविधा सती त्रिविधा पुनरनेन कारणविभागेन। सुहृत्परिषत् उदासीनपरिषत् प्रतिनिविष्टपरिषच्चेति। तत्र प्रतिनिविष्टायां परिषदि ज्ञानविज्ञानवचनप्रतिवचनशक्तिसम्पन्नायां मूढायां वा न कथञ्चित् केनचित् सह जल्पो विधीयते। मूढायां तु सुहृत्परिषद्युदासीनायां वा ज्ञानविज्ञानवचनप्रतिवचनशक्तिरन्तरेणाप्यदीप्तयशसा महाजनविद्विष्टेनापि सह जल्पो विधीयते। तद्विधेन च सह कथयता आविद्धदीर्घसूत्रसङ्कुलैर्वाक्यदण्डकैः कथयितव्यम्। अतिहृष्टं मुहुर्मुहुरुपहसता परन्निरूपयता च पर्षदमाकारैर्ब्रुवतश्चास्य वाक्यावकाशो न देयः। कष्टशब्दैश्च ब्रुवता वक्तव्यो नोच्यते अथवा पुनर्हीनाते प्रतिज्ञा इति। पुनश्चाहूयमानः प्रतिवक्तव्यः परिसंवत्सरो भवान् शिक्षस्व तावत् न त्वया गुरुरुपासितो नूनम् अथवा पर्याप्तमेतावत्ते। सकृदपि हि परिक्षेपिकन्निहतन्निहतमाहुरिति नास्य योगः कर्तव्यः कथञ्चित्। अप्येवं श्रेयसा सह विगृह्य वक्तव्यमित्याहुरेके। न त्वेवं ज्यायसा सह विग्रहं प्रशंसन्ति कुशलाः। प्रत्यवरेण तु सह समानाभिमतेन वा विगृह्य जल्पता सुहृत्परिषदि कथयितव्यम्। अथवाप्युदासीनपरिषद्यवधान श्रवणज्ञानविज्ञानोपधारण वचनप्रतिवचनशक्तिसम्पन्नायां कथयता चावहितेन परस्य साद्गुण्यदोषबलमवेक्षितव्यं। समवेक्ष्य च यत्रैनं श्रेष्ठं मन्येत नास्य तत्र जल्पं योजयेदनाविष्कृतमयोगं कुर्वन्। यत्र त्वेनमवरं मन्येत तत्रैवैनमाशु निगृह्णीयात्। तत्र खल्विमे प्रत्यवराणामाशु निग्रहे भवन्त्युपायाः। तद्यथा श्रुतहीनं महता सूत्रपाठेन अभिभवेत्। विज्ञानहीनं पुनः कष्टशब्देन वाक्येन। वाक्यधारणाहीनमाविद्धदीर्घसूत्रसङ्कुलैर्वाक्यदण्डकैः। प्रतिभाहीनं पुनर्वचनेन एकविधानेन अनेकार्थवाचिना। वचनशक्तिहीनमर्धोक्तस्य वाक्यस्याक्षेपेण अविशारदमपत्रपणेन कोपनमायासनेन भीरुं वित्रासनेन अनवहितन्नियमनेन इति। एवमेतैरुपायैः परमवरमभिभवेच्छीघ्रम्। तत्र श्लोकौ विगृह्य कथयेद्युक्त्या युक्तञ्च न निवारयेत्। विगृह्य भाषा तीव्रं हि केषाञ्चिद्द्रोहमावहेत्। नाकार्यमस्ति क्रुद्धस्य नावाच्यमपि विद्यते। कुशला नाभिनन्दन्ति कलहं समितौ सताम्।
एवं प्रवृत्ते वादे कुर्यात्। प्रागेव तावदिदं कर्तुं यतेत संधाय पर्षदायनभूतमात्मनः प्रकरणमादेशयितव्यं। यद्वा परस्य भृशदुर्गं स्यात् पक्षमथवा परस्य भृशं विमुखमानयेत्। परिषदि चोपसंहितायामशक्यमस्माभिर्वक्तुम्। एषैव ते परिषद्यथेष्टं यथायोगं यथाभिप्रायं वादं वादमर्यादां च स्थापयिष्यतीत्युक्त्वा तूष्णीमासीत्। तत्रेदं वादमर्यादालक्षणं भवति। इदं वाच्यम् इदमवाच्यम् एवं पराजितो भवतीति। इमानि तु खलु पदानि भृशग्वादमार्गज्ञानार्थमधिगम्यानि भवन्ति। तद्यथा वादः द्रव्यं गुणाः कर्म सामान्यं विशेषः समवायः प्रतिज्ञा स्थापना प्रतिष्ठापना हेतुः दृष्टान्तः उपनयः निगमनम् उत्तरं सिद्धान्तः शब्दः प्रत्यक्षम् अनुमानम् ऐतिह्यम् औपम्यं संशयः प्रयोजनं सव्यभिचारं जिज्ञासा व्यवसायः अर्थप्राप्तिः संभवः अनुयोज्यम् अननुयोज्यम् अनुयोगः प्रत्यनुयोगः वाक्यदोषः वाक्यप्रशंसा छलम् अहेतुः अतीतकालम् उपालम्भः परिहारः प्रतिज्ञाहानिः अभ्यनुज्ञा हेत्वन्तरम् अर्थान्तरं निग्रहस्थानमिति। तत्र वादो नाम स यत्परेण सह शास्त्रपूर्वकं विगृह्य कथयति। स च द्विविधः संग्रहेण जल्पः वितण्डा च। तत्र पक्षाश्रितयोर्वचनै जल्पः जल्पविपर्ययो वितण्डा। यथा एकस्य पक्षः पुनर्भवोऽस्तीति नास्तीत्यपरस्य तौ च स्वस्वपक्षहेतुभिः स्वस्वपक्षं स्थापयतः परपक्षमुद्भावयतः एष जल्पः। जल्पविपर्ययो वितण्डा। वितण्डा नाम परपक्षे दोषवचनमात्रमेव। द्रव्यगुणकर्मसामान्यविशेषसमवायाः स्वलक्षणैः श्लोकस्थाने पूर्वमुक्ताः। अथ प्रतिज्ञा। प्रतिज्ञा नाम साध्यवचनं यथा नित्यः पुरुष इति। अथ स्थापना। स्थापना नाम तस्या एव प्रतिज्ञाया हेतुदृष्टान्तोपनयनिगमनैः स्थापना। पूर्वं हि प्रतिज्ञा पश्चात् स्थापना। किं हि अप्रतिज्ञातं स्थापयिष्यति। यथा नित्यः पुरुष इति प्रतिज्ञा हेतुः अकृतकत्वादिति। दृष्टान्तः यथाकाशमिति। उपनयः यथा चाकृतकमाकाशं तच्च नित्यं तथा पुरुष इति। निगमनं तस्मान्नित्य इति। अथ प्रतिष्ठापना। प्रतिष्ठापना नाम या तस्या एव परप्रतिज्ञाया विपरीतार्थस्थापना। यथा अनित्यः पुरुष इति प्रतिज्ञा हेतुः ऐन्द्रियकत्वादिति। दृष्टान्तः यथा घट इति। उपनयो यथा घट ऐन्द्रियकः स चानित्यः तथा चायमिति। निगमनं तस्मादनित्य इति। अथ हेतुः। हेतुर्नामोपलब्धिकारणं तत्प्रत्यक्षम् अनुमानम् ऐतिह्यम् औपम्यमिति। एभिर्हेतुभिर्यदुपलभ्यते तत्तत्त्वम्। अथ दृष्टान्तः। दृष्टान्तो नाम यत्र मूर्खविदुषां बुद्धिसाम्यं यो वर्ण्यं वर्णयति। यथा अग्निरुष्णः द्रवमुदकं स्थिरा पृथिवी आदित्यः प्रकाशक इति। यथा आदित्यः प्रकाशकस्तथा सांख्यज्ञानं प्रकाशकमिति। उपनयो निगमनै चोक्तं स्थापना प्रतिष्ठापना व्याख्यायाम्। अथोत्तरम्। उत्तरं नाम साधर्म्योपदिष्टे हेतौ वैधर्म्यवचनं। वैधर्म्योपदिष्टे वा हेतौ
साधर्म्यवचनम्। यथा हेतुसधर्माणो विकाराः शीतकस्य हि व्याधेर्हेतुभिः साधर्म्यं हिमशिशिरवातसंस्पर्शाः इति ब्रुवतः परो ब्रूयात् हेतुविधर्माणो विकाराः यथा शरीरावयवानां दाहौष्ण्यकोथप्रपचने हेतुवैधर्म्यं हिमशिशिरवातसंस्पर्शा इति एतत् सविपर्ययमुत्तरम्। अथ सिद्धान्तः। सिद्धान्तो नाम स यः परीक्षकैर्बहुविधं परीक्ष्य हेतुभिश्च साधयित्वा स्थाप्यते निर्णयः। स चतुर्विधः। सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तश्चेति। तत्र सर्वतन्त्रसिद्धान्तो नाम तस्मिंस्तस्मिन् सर्वस्मिंस्तन्त्रे तत्तत्प्रसिद्धं। यथा सन्ति निदानानि, सन्ति व्याधयः, सन्ति सिद्ध्युपायाः साध्यानामिति। प्रतितन्त्रसिद्धान्तो नाम तस्मिंस्तस्मिन्नेकैकस्मिंस्तन्त्रे तत्तत्प्रसिद्धं। यथा अन्यत्राष्टौ रसाः षडत्र, पञ्चेन्द्रियाण्यत्र, षडिन्द्रियाण्यन्यत्र तन्त्रे। वातादिकृताः सर्वे विकारा यथान्यत्र, अत्र वातादिकृता भूतकृताश्च प्रसिद्धाः। अधिकरणसिद्धान्तो नाम स यस्मिन्नधिकरणे प्रस्तूयमाने सिद्धानि अन्यानि अपि अधिकरणानि भवन्ति। यथा न मुक्तः कर्मानुबन्धिकं कुरुते निःस्पृहत्वात् इति प्रस्तुते सिद्धाः कर्मफलमोक्षपुरुषप्रेत्यभावा भवन्ति। अभ्युपगमसिद्धान्तो नाम स यमर्थमसिद्धमपरीक्षितमनुपदिष्टमहेतुकं वा वादकालेऽभ्युपगच्छन्ति भिषजः तद्यथा द्रव्यं प्रधानमिति कृत्वा वक्ष्यामः, गुणाः प्रधानमिति कृत्वा वक्ष्यामः, वीर्यं प्रधानमिति कृत्वा वक्ष्यामः इत्येवमादिः। इति चतुर्विधः सिद्धान्तः। अथ शब्दः। शब्दो नाम वर्णसमाम्नायः। स चतुर्विधः। दृष्टार्थश्च अदृष्टार्थश्च सत्यश्च अनृतश्चेति। तत्र दृष्टार्थो नाम त्रिभिर्हेतुभिर्दोषाः प्रकुप्यन्ति, षड्भिरुपक्रमैश्च प्रशाम्यन्ति सति श्रोत्रादिसद्भावे शब्दादिग्रहणमिति। अदृष्टार्थः पुनः अस्ति प्रेत्यभावः, अस्ति मोक्ष इति। सत्यो नाम यथार्थभूतः। सन्त्यायुर्वेदोपदेशाः, सन्ति सिद्ध्युपायाः साध्यानां व्याधीनां, सन्त्यारम्भफलानीति। सत्यविपर्ययश्चानृतः। अथ प्रत्यक्षं। प्रत्यक्षं नाम तद्यदात्मना चेन्द्रियैश्च स्वयमुपलभ्यते। तत्रात्मप्रत्यक्षाः सुखदुःखेच्छाद्वेषादयः, शब्दादयस्त्विन्द्रियप्रत्यक्षाः। अथानुमानम्। अनुमानं नाम तर्को युक्त्यपेक्षः। यथा अग्निजरणशक्त्या, बलं व्यायामशक्त्या, श्रोत्रादीनि शब्दादिग्रहणेन इति एवमादि। अथ ऐतिह्यम्। ऐतिह्यं नाम आप्तोपदेशो वेदादिः। अथ औपम्यम्। औपम्यं नाम यदन्येनान्यस्य सादृश्यमधिकृत्य प्रकाशनं। यथा दण्डेन दण्डकस्य, धनुषा धनुःस्तम्भस्य, इश्वासेनारोग्यदस्येति। अथ संशयः। संशयो नाम सन्देहलक्षणानुसन्दिग्धेष्वर्थेष्वनिश्चयः। यथा दृष्टा हि आयुष्मल्लक्षणैरुपेताश्चानुपेताश्च तथा सक्रियाश्चाक्रियाश्च पुरुषाः, शीघ्रभङ्गाश्चिरजीविनश्च एतदुभयदृष्टत्वात् संशयः। किमस्ति खल्वकालमृत्युरुत नास्तीति। अथ प्रयोजनं। प्रयोजनं नाम यदर्थमारभ्यन्त आरम्भाः। यथा यद्यकालमृत्युरस्ति
ततोऽहमात्मानमायुष्यैरुपचरिष्यामि अनायुष्याणि च परिहरिष्यामि कथं मामकालमृत्युः प्रसहेतेति। अथ सव्यभिचारम्। सव्यभिचारं नाम यद्व्यभिचरणं यथा भवेदिदमौषधमस्मिन् व्याधौ यौगिकमथवा नेति। अथ जिज्ञासा। जिज्ञासा नाम परीक्षा यथा भेषजपरीक्षोत्तरकालमुपदेक्ष्यते। अथ व्यवसायः। व्यवसायो नाम निश्चयः यथा वातिक एवायं व्याधिः इदमेवास्य भेषजं चेति। अथार्थप्राप्तिः। अर्थप्राप्तिर्नाम यत्रैकेनार्थेन उक्तेन अपरस्यार्थस्यानुक्तस्यापि सिद्धिः। यथा नायं सन्तर्पणसाध्यो व्याधिरित्युक्ते भवति अर्थप्राप्तिः अपतर्पणसाध्योऽयमिति। नानेन दिवा भोक्तव्यमित्युक्ते भवत्यर्थप्राप्तिः निशि भोक्तव्यमिति। अथ सम्भवः। यो यतः सम्भवति स तस्य सम्भवः। यथा षड्धातवो गर्भस्य व्याधेरहितं हितमारोग्यस्य इति। अथानुयोज्यम्। अनुयोज्यं नाम यद्वाक्यं वाक्यदोषयुक्तं तत्। सामान्यतो व्याहृतेषु अर्थेषु वा विशेषग्रहणार्थं यद्वाक्यं तदप्यनुयोज्यं। यथा संशोधनसाध्योऽयं व्याधिः इत्युक्ते किं वमनसाध्योऽयं किं वा विरेचनसाध्यः इत्यनुयुज्यते। अथ अननुयोज्यम्। अननुयोज्यं नाम अतो विपर्ययेण यथा अयमसाध्यः। अथ अनुयोगः। अनुयोगो नाम स यत्तद्विद्यानां तद्विद्यैरेव सार्धं तन्त्रे तन्त्रैकदेशे वा प्रश्नः प्रश्नैकदेशो वा ज्ञानविज्ञानवचनप्रतिवचनपरीक्षार्थमादिश्यते। यथा नित्यः पुरुषः इति प्रतिज्ञाते यत् परः को हेतुः इति आह सोऽनुयोगः। अथ प्रत्यनुयोगः। प्रत्यनुयोगो नाम अनुयोगस्य अनुयोगः। यथा अस्य अनुयोगस्य पुनः को हेतुरिति। अथ वाक्यदोषः। वाक्यदोषो नाम यथा खलु अस्मिन्नर्थे न्यूनम् अधिकम् अनर्थकम् अपार्थकं विरुद्धं चेति। एतानि हि अन्तरेण न प्रकृतोऽर्थः प्रणशयेत्। तत्र न्यूनं प्रतिज्ञाहेतूदाहरणोपनयनिगमनानामन्यतमेनापि न्यूनं न्यूनं भवति। यद्वा बहूपदिष्टहेतुकमेकेन हेतुना साध्यते तच्च न्यूनम्। अथाधिकम्। अधिकं नाम यन्न्यूनविपरीतं यद्वायुर्वेदे भाष्यमाणे बार्हस्पत्यमौशनसमन्यद्वा यत्किञ्चिदप्रतिसम्बद्धार्थमुच्यते। यद्वा सम्बद्धार्थमपि द्विरभिधीयते तत् पुनरुक्तदोषत्वादधिकम्। तच्च पुनरुक्तं द्विविधम्। अर्थपुनरुक्तं शब्दपुनरुक्तं च। तत्र अर्थपुनरुक्तं यथा भेषजमौषधं साधनमिति। शब्दपुनरुक्तं पुनर्भेषजं भेषजमिति। अथ अनर्थकम्। अनर्थकं नाम यद्वचनमक्षरग्राममात्रमेव स्यात् पैचवर्गवन्न चार्थतो गृह्यते। अथ अपार्थकम्। अपार्थकं नाम यदर्थवच्च परस्परेण असंयुज्यमानार्थकं यथा चक्रनक्रवंशवज्रनिशाकरा इति। अथ विरुद्धम्। विरुद्धं नाम यद्दृष्टान्तसिद्धान्तसमयैर्विरुद्धं। तत्र पूर्वं दृष्टान्तसिद्धान्तावुक्तौ समयः पुनस्त्रिधा भवति। यथा आयुर्वेदिकसमयः याज्ञिकसमयः मोक्षशास्त्रिकसमयश्चेति। तत्र आयुर्वेदिकसमयः चतुष्पादं भेषजमिति। याज्ञिकसमयः आलभ्या यजमानैः पशव इति। मोक्षशास्त्रिकसमयः सर्वभूतेष्वहिंसेति। तत्र स्वसमयविपरीतमुच्यमानं विरुद्धं भवति इति वाक्यदोषाः। अथ वाक्यप्रशंसा। वाक्यप्रशंसा नाम यथा
खलु अस्मिन्नर्थे तु अन्यूनम् अनधिकम् अर्थवत् अनपार्थकम् अविरुद्धम् अधिगतपदार्थं चेति यत्तद्वाक्यमननुयोज्यमिति प्रशस्यते। अथ छलं छलन्नाम परिषठमर्थाभासमनर्थकं वाग्वस्तुमात्रमेव। तद्विविधं वाक्छलं सामान्यच्छलं च। तत्र वाक्छलन्नाम यथा कश्चित् ब्रूयात् नवतन्त्रोऽयं भिषगिति, अथ भिषग् ब्रूयात् नाहन्नवतन्त्र एकतन्त्रोऽहमिति, परो ब्रूयात् नाहं ब्रवीमि नवतन्त्राणि तवेति, अपि तु नवाभ्यस्तं ते तन्त्रमिति। भिषग् ब्रूयात् न मया नवाभ्यस्तं तन्त्रम् अनेकधा अभ्यस्तं मया तन्त्रमिति, एतद्वाक्छलम्। सामान्यच्छलन्नाम यथा व्याधिप्रशमनायौषधमित्युक्ते परो ब्रूयात् सत् सत्प्रशमनायेति किन्नु भवानाह, सन् हि रोगः सदौषधं, यदि च सत् सत्प्रशमनाय भवति तत्र सत्कासः सत्क्षयः सत्सामान्यात् कासस्ते क्षयप्रशमनाय भविष्यतीति, एतत् सामान्यच्छलम्। अथ अहेतुः अहेतुर्नाम प्रकरणसमः संशयसमः वर्ण्यसमश्चेति। तत्र प्रकरणसमो नाम अहेतुर्यथा अन्यः शरीरादात्मा नित्य इति, परो ब्रूयात् यस्मादन्यः शरीरादात्मा तस्मान्नित्यः, शरीरं हि अनित्यमतो विधर्मिणा चात्मना भवितव्यमित्येष चाहेतुः, न हि य एव पक्षः स एव हेतुरिति। संशयसमो नाम अहेतुर्य एव संशयहेतुः स एव संशयच्छेदहेतुः। यथा अयमायुर्वेदैकदेशमाह किन्वयं चिकित्सकः स्यान्न वा इति संशये परो ब्रूयात् यस्मादयमायुर्वेदैकदेशमाह तस्माच्चिकित्सकोऽयमिति, न च संशयच्छेदहेतुं विशेषयति, एष चाहेतुः। न हि य एव संशयहेतुः स एव संशयच्छेदहेतुर्भवति। वर्ण्यसमो नाम अहेतुः यो हेतुर्वर्ण्याविशिष्टः, यथा कश्चित् ब्रूयात् अस्पर्शत्वात् बुद्धिरनित्या शब्दवदिति। अत्र वर्ण्यः शब्दो बुद्धिरपि वर्ण्या तदुभयवर्ण्याविशिष्टत्वाद् वर्ण्यसमोऽप्यहेतुः। अथातीतकालम् अतीतकालन्नाम यत् पूर्वं वाच्यं तत्पश्चादुच्यते, तत्कालातीतत्वादग्राह्यं भवतीति। पूर्वं वा निग्रहप्राप्तमनिगृह्य परिगृह्य पक्षान्तरितं पश्चान्निगृहीते तत्तस्यातीतकालत्वान्निग्रहवचनमसमर्थं भवतीति। अथोपालम्भः उपालम्भो नाम हेतोर्दोषवचनं, यथा पूर्वमहेतवो हेत्वाभासा व्याख्याताः। अथ परिहारः परिहारो नाम तस्यैव दोषवचनस्य परिहरणं, यथा नित्यमात्मनि शरीरस्थे जीवलिङ्गान्युपलभ्यन्ते तस्य चापगमान्नोपलभ्यन्ते, तस्मादन्यः शरीरादात्मा नित्यश्चेति। अथ प्रतिज्ञाहानिः प्रतिज्ञाहानिर्नाम सा पूर्वपरिगृहीतां प्रतिज्ञां पर्यनुयुक्तो यत्परित्यजति, यथा प्राक्प्रतिज्ञां कृत्वा नित्यः पुरुष इति पर्यनुयुक्तस्त्वाह अनित्य इति। अथाभ्यनुज्ञा अभ्यनुज्ञा नाम सा य इष्टानिष्टाभ्युपगमः। अथ हेत्वन्तरं हेत्वन्तरं नाम प्रकृतहेतौ वाच्ये यद्विकृतहेतुमाह। अथ अर्थान्तरम् अर्थान्तरं नाम एकस्मिन् वक्तव्ये अपरं यदाह, यथा ज्वरलक्षणे वाच्ये प्रमेहलक्षणमाह। अथ निग्रहस्थानं निग्रहस्थानं नाम पराजयप्राप्तिः, तच्च त्रिरभिहितस्य वाक्यस्यापरिज्ञानं परिषदि विज्ञानवत्यां यद्वा अननुयोज्यस्यानुयोगोऽनुयोज्यस्य चाननुयोगः
प्रतिज्ञाहानिः अभ्यनुज्ञा कालातीतवचनम् अहेतुः न्यूनम् अधिकं व्यर्थम् अनर्थकं पुनरुक्तं विरुद्धं हेत्वन्तरम् अर्थान्तरञ् च निग्रहस्थानम् इति वादमार्गपदानि यथोद्देशमभिनिर्दिष्टानि भवन्ति। वादस्तु खलु भिषजां प्रवर्तमानो प्रवर्तेत आयुर्वेद एव नान्यत्र। अत्र हि वाक्यप्रतिवाक्यविस्तराः केवलाश्चोपपत्तयः सर्वाधिकरणेषु ताः सर्वाः समेक्ष्यावेक्ष्य सर्वं वाक्यं ब्रूयात्। नाप्रकृतकम् अशास्त्रमपरीक्षितम् असाधकमाकुलमव्यापकं वा सर्वं च हेतुमद् ब्रूयात्। हेतुमन्तो हि अकलुषाः सर्व एव वादविग्रहाश्चिकित्सिते कारणभूताः प्रशस्तबुद्धिवर्धकत्वात्। सर्वारम्भसिद्धिं हि आवहति अनुपहता बुद्धिः।